श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। ततोऽहं सहसा क्षिप्तः। ततोऽहं सहसा क्षिप्तः। श्वसनेन महात्मना। श्वसनेन महात्मना। ततोऽहं सहसा क्षिप्तः। ततोऽहं सहसा क्षिप्तः। श्वसनेन महात्मना। श्वसनेन महात्मना। अस्मिन् लवणतो ये च। अस्मिन् लवणतो ये च। प्रक्षिप्त प्लवगोत्तम। प्रक्षिप्त प्लवगोत्तम। अस्मिन् लवणतो ये च। अस्मिन् लवणतो ये च। प्रक्षिप्त प्लवगोत्तम। प्रक्षिप्त प्लवगोत्तम। ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना। अस्मिन् लवणतो ये च प्रक्षिप्त प्लवगोत्तम। गुप्तपक्ष समग्रश्च। गुप्तपक्ष समग्रश्च। तव पित्राभिरक्षितः। तव पित्राभिरक्षितः। गुप्तपक्ष समग्रश्च। गुप्तपक्ष समग्रश्च। तव पित्राभिरक्षितः। तव पित्राभिरक्षितः। ततोऽहं मानयामि त्वाम्। ततोऽहं मानयामि त्वाम्। मान्यो हि मम मारुतः। मान्यो हि मम मारुतः। ततोऽहं मानयामि त्वाम्। ततोऽहं मानयामि त्वाम्। मान्यो हि मम मारुतः। मान्यो हि मम मारुतः। गुप्तपक्ष समग्रश्च तव पित्राभिरक्षितः। ततोऽहं मानयामि त्वाम् मान्यो हि मम मारुतः। त्वया मे ह्येष सम्बन्धः। त्वया मे ह्येष सम्बन्धः। कपिमुख्य महागुणः। कपिमुख्य महागुणः। त्वया मे ह्येष सम्बन्धः। त्वया मे ह्येष सम्बन्धः। कपिमुख्य महागुणः। कपिमुख्य महागुणः। अस्मिन्नेवं गते कार्ये। अस्मिन्नेवं गते कार्ये। सागरस्य ममैव च। सागरस्य ममैव च। अस्मिन्नेवं गते कार्ये। अस्मिन्नेवं गते कार्ये। सागरस्य ममैव च। सागरस्य ममैव च। त्वया मे ह्येष सम्बन्धः कपिमुख्य महागुणः। अस्मिन्नेवं गते कार्ये सागरस्य ममैव च। प्रीतिं प्रीतमना कर्तुं। प्रीतिं प्रीतमना कर्तुं। त्वमर्हसि महाकपे। त्वमर्हसि महाकपे। प्रीतिं प्रीतमना कर्तुं। प्रीतिं प्रीतमना कर्तुं। त्वमर्हसि महाकपे। त्वमर्हसि महाकपे। श्रमं मोक्षय पूजां च। श्रमं मोक्षय पूजां च। गृहाण कपिसत्तम। गृहाण कपिसत्तम। श्रमं मोक्षय पूजां च। श्रमं मोक्षय पूजां च। गृहाण कपिसत्तम। गृहाण कपिसत्तम। प्रीतिं प्रीतमना कर्तुं त्वमर्हसि महाकपे। श्रमं मोक्षय पूजां च गृहाण कपिसत्तम। प्रीतिं च बहुमन्यस्व। प्रीतिं च बहुमन्यस्व। प्रीतोऽस्मि तव दर्शनात्। प्रीतोऽस्मि तव दर्शनात्। प्रीतिं च बहुमन्यस्व। प्रीतिं च बहुमन्यस्व। प्रीतोऽस्मि तव दर्शनात्। प्रीतोऽस्मि तव दर्शनात्। एवमुक्तः कपिश्रेष्ठः। एवमुक्तः कपिश्रेष्ठः। तं न गोत्तममब्रवीत्। तं न गोत्तममब्रवीत्। एकमुक्तः कपिश्रेष्ठः। एवमुक्तः कपिश्रेष्ठः। तं न गोत्तममब्रवीत्। तं न गोत्तममब्रवीत्। प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात्। एवमुक्तः कपिश्रेष्ठः तं न गोत्तममब्रवीत्। प्रीतोऽस्मि कृतमातिथ्यम्। प्रीतोऽस्मि कृतमातिथ्यम्। मन्युरेषोपनीयताम्। मन्युरेषोपनीयताम्। प्रीतोऽस्मि कृतमातिथ्यम्। प्रीतोऽस्मि कृतमातिथ्यम्। मन्युरेषोपनीयताम्। मन्युरेषोपनीयताम्। प्रीतोऽस्मि कृतमातिथ्यम्। प्रीतोऽस्मि कृतमातिथ्यम्। मन्युरेषोपनीयताम्। मन्युरेषोपनीयताम्। त्वरते कार्यकालो मे। त्वरते कार्यकालो मे। यहश्च व्यतिवर्तते। यहश्च व्यतिवर्तते। त्वरते कार्यकालो मे। त्वरते कार्यकालो मे। ह्यहश्च व्यतिवर्तते। ह्यहश्च व्यतिवर्तते। प्रीतोऽस्मि कृतमातिथ्यम् मन्युरेषोपनीयताम्। त्वरते कार्यकालो मे यहश्च व्यतिवर्तते। प्रतिज्ञा च मया दत्ता। प्रतिज्ञा च मया दत्ता। न स्थातव्यम् इहान्तरा। न स्थातव्यम् इहान्तरा। प्रतिज्ञा च मया दत्ता। प्रतिज्ञा च मया दत्ता। न स्थातव्यम् इहान्तरा। न स्थातव्यम् इहान्तरा। इत्युक्त्वा पाणिना शैलम्। इत्युक्त्वा पाणिना शैलम्। आलभ्य हरिपुङ्गवः। आलभ्य हरिपुङ्गवः। इत्युक्त्वा पाणिना शैलम्। इत्युक्त्वा पाणिना शैलम्। आलभ्य हरिपुङ्गवः। आलभ्य हरिपुङ्गवः। प्रतिज्ञा च मया दत्ता न स्थातव्यम् इहान्तरा। इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः। जगामाकाशमाविश्य। जगामाकाशमाविश्य। वीर्यवान् प्रहसन्निव। वीर्यवान् प्रहसन्निव। जगामाकाशमाविश्य। जगामाकाशमाविश्य। वीर्यवान् प्रहसन्निव। वीर्यवान् प्रहसन्निव। सपर्वतसमुद्राभ्याम्। सपर्वतसमुद्राभ्याम्। बहुमानादवेक्षितः। बहुमानादवेक्षितः। सपर्वतसमुद्राभ्याम्। सपर्वतसमुद्राभ्याम्। बहुमानादवेक्षितः। बहुमानादवेक्षितः। जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव। सपर्वतसमुद्राभ्याम् बहुमानादवेक्षितः। पूजितश्चोपपन्नाभिः। पूजितश्चोपपन्नाभिः। आशीर्भिरनिलात्मजः। आशीर्भिरनिलात्मजः। पूजितश्चोपपन्नाभिः। पूजितश्चोपपन्नाभिः। आशीर्भिरनिलात्मजः। आशीर्भिरनिलात्मजः। अतोर्ध्वं दूरमुत्पत्य। अतोर्ध्वं दूरमुत्पत्य। हित्वा शैलमहार्णवो। हित्वा शैलमहार्णवो। अतोर्ध्वं दूरमुत्पत्य। अतोर्ध्वं दूरमुत्पत्य। हित्वा शैलमहार्णवो। हित्वा शैलमहार्णवो। पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः। अतोर्ध्वं दूरमुत्पत्य हित्वा शैलमहार्णवौ। पितुः पन्थानमास्थाय। पितुः पन्थानमास्थाय। जगाम विमलेम्बरे। जगाम विमलेम्बरे। पितुः पन्थानमास्थाय। पितुः पन्थानमास्थाय। जगाम विमलेम्बरे। जगाम विमलेम्बरे। ततश्चोर्ध्वगतिं प्राप्य। ततश्चोर्ध्वगतिं प्राप्य। गिरिं तमवलोकयन्। गिरिं तमवलोकयन्। ततश्चोर्ध्वगतिं प्राप्य। ततश्चोर्ध्वगतिं प्राप्य। गिरिं तमवलोकयन्। गिरिं तमवलोकयन्। पितुः पन्थानमास्थाय जगाम विमलेम्बरे। ततश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन्। वायुसूनुर्निरालम्बे। वायुसूनुर्निरालम्बे। जगाम विमलेम्बरे। जगाम विमलेम्बरे। वायुसूनुर्निरालम्बे। वायुसूनुर्निरालम्बे। जगाम विमलेम्बरे। जगाम विमलेम्बरे। तद्वितीयं हनुमतः। तद्वितीयं हनुमतः। दृष्ट्वा कर्म सुदुष्करम्। दृष्ट्वा कर्म सुदुष्करम्। तद्वितीयं हनुमतः। तद्वितीयं हनुमतः। दृष्ट्वा कर्म सुदुष्करम्। दृष्ट्वा कर्म सुदुष्करम्। वायुसूनुर्निरालम्बे जगाम विमलेम्बरे। तद्वितीयं हनुमतः दृष्ट्वा कर्म सुदुष्करम्। प्रशशंसुः सुरा सर्वे। प्रशशंसुः सुरा सर्वे। सिद्धाश्च परमर्षयः। सिद्धाश्च परमर्षयः। प्रशशंसुः सुरा सर्वे। प्रशशंसुः सुरा सर्वे। सिद्धाश्च परमर्षयः। सिद्धाश्च परमर्षयः। देवताश्च भवन् हृष्टाः। देवताश्च भवन् हृष्टाः। तत्रस्थास्तस्य कर्मणा। तत्रस्थास्तस्य कर्मणा। देवताश्च भवन् हृष्टाः। देवताश्च भवन् हृष्टाः। तत्रस्थास्तस्य कर्मणा। तत्रस्थास्तस्य कर्मणा। प्रशंसुः सुरा सर्वे सिद्धाश्च परमर्षयः। देवताश्च भवन् हृष्टाः तत्रस्थास्तस्य कर्मणा। काञ्चनस्य सुनाभस्य। काञ्चनस्य सुनाभस्य। सहस्राक्षश्च वासवः। सहस्राक्षश्च वासवः। काञ्चनस्य सुनाभस्य। काञ्चनस्य सुनाभस्य। सहस्राक्षश्च वासवः। सहस्राक्षश्च वासवः। उवाच वचनं श्रीमान्। उवाच वचनं श्रीमान्। परितोषा सगद्गदम्। परितोषा सगद्गदम्। उवाच वचनं श्रीमान्। उवाच वचनं श्रीमान्। परितोषा सगद्गदम्। परितोषा सगद्गदम्। काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः। उवाच वचनं श्रीमान् परितोषा सगद्गदम्। सुनाभं पर्वतश्रेष्ठम्। सुनाभं पर्वतश्रेष्ठम्। स्वयमेव शचीपतिः। स्वयमेव शचीपतिः। सुनाभं पर्वतश्रेष्ठम्। सुनाभं पर्वतश्रेष्ठम्। स्वयमेव शचीपतिः। स्वयमेव शचीपतिः। हिरण्यनाभः शैलेन्द्र। हिरण्यनाभः शैलेन्द्र। परितुष्टोऽस्मि ते भृशम्। परितुष्टोऽस्मि ते भृशम्। हिरण्यनाभः शैलेन्द्र। हिरण्यनाभः शैलेन्द्र। परितुष्टोऽस्मि ते भृशम्। परितुष्टोऽस्मि ते भृशम्। सुनाभं पर्वतश्रेष्ठम् स्वयमेव शचीपतिः। हिरण्यनाभः शैलेन्द्र परितुष्टोऽस्मि ते भृशम्। अभयं ते प्रयच्छामि। अभयं ते प्रयच्छामि। तिष्ठ सौम्य यथा सुखम्। तिष्ठ सौम्य यथा सुखम्। अभयं ते प्रयच्छामि। अभयं ते प्रयच्छामि। तिष्ठ सौम्य यथा सुखम्। तिष्ठ सौम्य यथा सुखम्। साह्यं कृतं त्वया सौम्य। साह्यं कृतं त्वया सौम्य। विक्रान्तस्य हनुमतः। विक्रान्तस्य हनुमतः। साह्यं कृतं त्वया सौम्य। साह्यं कृतं त्वया सौम्य। विक्रान्तस्य हनुमतः। विक्रान्तस्य हनुमतः। अभयं ते प्रयच्छामि। तिष्ठ सौम्य यथा सुखम्। साह्यं कृतं त्वया सौम्य। विक्रान्तस्य हनुमतः। क्रमतो योजनशतम्। क्रमतो योजनशतम्। निर्भयस्य भये सति। निर्भयस्य भये सति। क्रमतो योजनशतम्। क्रमतो योजनशतम्। निर्भयस्य भये सति। निर्भयस्य भये सति। रामस्यैष हितायैव। रामस्यैष हितायैव। याति दाशरथेर्हरिः। याति दाशरथेर्हरिः। रामस्यैष हितायैव। रामस्यैष हितायैव। याति दाशरथेर्हरिः। याति दाशरथेर्हरिः। क्रमतो योजनशतम् निर्भयस्य भये सति। रामस्यैष हितायैव। याति दाशरथेर्हरिः। सत्क्रियां कुर्वता तस्य। सत्क्रियां कुर्वता तस्य। तोषितोऽस्मि भृशं त्वया। तोषितोऽस्मि भृशं त्वया। सत्क्रियां कुर्वता तस्य। सत्क्रियां कुर्वता तस्य। तोषितोऽस्मि भृशं त्वया। तोषितोऽस्मि भृशं त्वया। ततः प्रहर्षम् अगमद्। ततः प्रहर्षम् अगमद्। विपुलं पर्वतोत्तमः। विपुलं पर्वतोत्तमः। ततः प्रहर्षम् अगमद्। ततः प्रहर्षम् अगमद्। विपुलं पर्वतोत्तमः। विपुलं पर्वतोत्तमः। सत्क्रियां कुर्वता तस्य तोषितोऽस्मि भृशं त्वया। ततः प्रहर्षम् अगमद् विपुलं पर्वतोत्तमः। देवतानां पतिं दृष्ट्वा। देवतानां पतिं दृष्ट्वा। परितुष्टं शतक्रतुं। परितुष्टं शतक्रतुं। देवतानां पतिं दृष्ट्वा। देवतानां पतिं दृष्ट्वा। परितुष्टं शतक्रतुं। परितुष्टं शतक्रतुं। स वै दत्तवरशैलो। स वै दत्तवरशैलो। बभूवावस्थितस्तदा। बभूवावस्थितस्तदा। स वै दत्तवरशैलो। स वै दत्तवरशैलो। बभूवावस्थितस्तदा। बभूवावस्थितस्तदा। देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरशैलो बभूवावस्थितस्तदा। हनूमांश्च मुहूर्तेन। हनूमांश्च मुहूर्तेन। व्यतिचक्रामसागरम्। व्यतिचक्रामसागरम्। हनूमांश्च मुहूर्तेन। हनूमांश्च मुहूर्तेन। व्यतिचक्रामसागरम्। व्यतिचक्रामसागरम्। ततो देवास गन्धर्वाः। ततो देवास गन्धर्वाः। सिद्धाश्च परमर्षयः। सिद्धाश्च परमर्षयः। ततो देवास गन्धर्वाः। ततो देवास गन्धर्वाः। सिद्धाश्च परमर्षयः। सिद्धाश्च परमर्षयः। हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः। अब्रुवन् सूर्यसङ्काशाम्। अब्रुवन् सूर्यसङ्काशाम्। सुरसां नागमातरम्। सुरसां नागमातरम्। अब्रुवन् सूर्यसङ्काशाम्। अब्रुवन् सूर्यसङ्काशाम्। सुरसां नागमातरम्। सुरसां नागमातरम्। अयं वातात्मजः श्रीमान्। अयं वातात्मजः श्रीमान्। प्लवते सागरोपरि। प्लवते सागरोपरि। अयं वातात्मजः श्रीमान्। अयं वातात्मजः श्रीमान्। प्लवते सागरोपरि। प्लवते सागरोपरि। अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि। हनूमान् नाम तस्य त्वम्। हनूमान् नाम तस्य त्वम्। मुहूर्तं विघ्नमाचर। मुहूर्तं विघ्नमाचर। हनूमान् नाम तस्य त्वम्। हनूमान् नाम तस्य त्वम्। मुहूर्तं विघ्नमाचर। मुहूर्तं विघ्नमाचर। राक्षसं रूपमास्थाय। राक्षसं रूपमास्थाय। सुघोरं पर्वतोपमम्। सुघोरं पर्वतोपमम्। राक्षसं रूपमास्थाय। राक्षसं रूपमास्थाय। सुघोरं पर्वतोपमम्। सुघोरं पर्वतोपमम्। हनूमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर। राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम्। दंश्राकरालं पिङ्गाक्षं। दंश्राकरालं पिङ्गाक्षं। वक्त्रं कृत्वा नभस्पृशं। वक्त्रं कृत्वा नभस्पृशं। दंश्राकरालं पिङ्गाक्षं। दंश्राकरालं पिङ्गाक्षं। वक्त्रं कृत्वा नभस्पृशं। वक्त्रं कृत्वा नभस्पृशं। बलमिच्छामहे ज्ञातुं। बलमिच्छामहे ज्ञातुं। भूयश्चास्य पराक्रमम्। भूयश्चास्य पराक्रमम्। बलमिच्छामहे ज्ञातुं। बलमिच्छामहे ज्ञातुं। भूयश्चास्य पराक्रमम्। भूयश्चास्य पराक्रमम्। दंश्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं। बलमिच्छामहे ज्ञातुं। भूयश्चास्य पराक्रमम्। त्वां विजेष्यत्युपायेन। त्वां विजेष्यत्युपायेन। विषादं वा गमिष्यति। विषादं वा गमिष्यति। त्वां विजेष्यत्युपायेन। त्वां विजेष्यत्युपायेन। विषादं वा गमिष्यति। विषादं वा गमिष्यति। एवमुक्ता तु सा देवी। एवमुक्ता तु सा देवी। दैवतैरभिसत्कृता। दैवतैरभिसत्कृता। एवमुक्ता तु सा देवी। एवमुक्ता तु सा देवी। दैवतैरभिसत्कृता। दैवतैरभिसत्कृता। त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति। एवमुक्ता तु सा देवी दैवतैरभिसत्कृता। समुद्रमध्ये सुरसा। समुद्रमध्ये सुरसा। बिभ्रति राक्षसं वपुः। बिभ्रति राक्षसं वपुः। समुद्रमध्ये सुरसा। समुद्रमध्ये सुरसा। बिभ्रति राक्षसं वपुः। बिभ्रति राक्षसं वपुः। विकृतं च विरूपं च। विकृतं च विरूपं च। सर्वस्य च भयावहम्। सर्वस्य च भयावहम्। विकृतं च विरूपं च। विकृतं च विरूपं च। सर्वस्य च भयावहम्। सर्वस्य च भयावहम्। समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः। विकृतं च विरूपं च सर्वस्य च भयावहम्। प्लवमानं हनूमन्तम्। प्लवमानं हनूमन्तम्। आवृत्येदमुवाचः। आवृत्येदमुवाचः। प्लवमानं हनूमन्तम्। प्लवमानं हनूमन्तम्। आवृत्येदमुवाचः। आवृत्येदमुवाचः। मम भक्षप्रदिष्टस्त्वम्। मम भक्षप्रदिष्टस्त्वम्। ईश्वरैर्वानरर्षभ। ईश्वरैर्वानरर्षभ। मम भक्षप्रदिष्टस्त्वम्। मम भक्षप्रदिष्टस्त्वम्। ईश्वरैर्वानरर्षभ। ईश्वरैर्वानरर्षभ। प्लवमानं हनूमन्तम् आवृत्येदमुवाचः। मम भक्षप्रदिष्टस्त्वम् ईश्वरैर्वानरर्षभ। अहं त्वां भक्षयिष्यामि। अहं त्वां भक्षयिष्यामि। प्रविशेदं ममाननम्। प्रविशेदं ममाननम्। अहं त्वां भक्षयिष्यामि। अहं त्वां भक्षयिष्यामि। प्रविशेदं ममाननम्। प्रविशेदं ममाननम्। एवमुक्तः सुरसया। एवमुक्तः सुरसया। प्राञ्जलिर्वानरर्षभः। प्राञ्जलिर्वानरर्षभः। एवमुक्तः सुरसया। एवमुक्तः सुरसया। प्राञ्जलिर्वानरर्षभः। प्राञ्जलिर्वानरर्षभः। अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम्। एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः। प्रहृष्टवदनः श्रीमान्। प्रहृष्टवदनः श्रीमान्। सुरसां वाक्यमब्रवीत्। सुरसां वाक्यमब्रवीत्। प्रहृष्टवदनः श्रीमान्। प्रहृष्टवदनः श्रीमान्। सुरसां वाक्यमब्रवीत्। सुरसां वाक्यमब्रवीत्। रामो दाशरथि श्रीमान्। रामो दाशरथि श्रीमान्। प्रविष्टो दण्डकावनम्। प्रविष्टो दण्डकावनम्। रामो दाशरथि श्रीमान्। रामो दाशरथि श्रीमान्। प्रविष्टो दण्डकावनम्। प्रविष्टो दण्डकावनम्। प्रविष्टवदनः श्रीमान् सुरसां वाक्यमब्रवीत्। रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा। लक्ष्मणेन सह भ्रात्रा। वैदेह्या चापि भार्यया। वैदेह्या चापि भार्यया। लक्ष्मणेन सह भ्रात्रा। लक्ष्मणेन सह भ्रात्रा। वैदेह्या चापि भार्यया। वैदेह्या चापि भार्यया। अन्यकार्यविषक्तस्य। अन्यकार्यविषक्तस्य। बद्धवैरस्य राक्षसैः। बद्धवैरस्य राक्षसैः। अन्यकार्यविषक्तस्य। अन्यकार्यविषक्तस्य। बद्धवैरस्य राक्षसैः। बद्धवैरस्य राक्षसैः। लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया। अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः। तस्य सीता हृता भार्या। तस्य सीता हृता भार्या। रावणेन यशस्विनी। रावणेन यशस्विनी। तस्य सीता हृता भार्या। तस्य सीता हृता भार्या। रावणेन यशस्विनी। रावणेन यशस्विनी। तस्या सकाशं दूतोऽहम्। तस्या सकाशं दूतोऽहम्। गमिष्ये रामशासनात्। गमिष्ये रामशासनात्। तस्या सकाशं दूतोऽहम्। तस्या सकाशं दूतोऽहम्। गमिष्ये रामशासनात्। गमिष्ये रामशासनात्। तस्य सीता हृता भार्या रावणेन यशस्विनी। तस्या सकाशं दूतोऽहम् गमिष्ये रामशासनात्। कर्तुमर्हसि रामस्य। कर्तुमर्हसि रामस्य। साख्यं विषयवासिनी। साख्यं विषयवासिनी। कर्तुमर्हसि रामस्य। कर्तुमर्हसि रामस्य। साख्यं विषयवासिनी। साख्यं विषयवासिनी। अथवा मैथिलीं दृष्ट्वा। अथवा मैथिलीं दृष्ट्वा। रामं चाक्लिष्टकारिणम्। रामं चाक्लिष्टकारिणम्। अथवा मैथिलीं दृष्ट्वा। अथवा मैथिलीं दृष्ट्वा। रामं चाक्लिष्टकारिणम्। रामं चाक्लिष्टकारिणम्। कर्तुमर्हसि रामस्य साख्यं विषयवासिनी। अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम्।